नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः 15तमः श्लोकः अहमत्र पठामि। युज्यन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। अथ श्लोकस्य पदच्छेदः। युज्यन् एवं सदा आत्मानं योगी नियतमानसः शान्तिं निर्वाणम् अपरां मत्संस्थाम् अधिगच्छति। अनन्तरम् अन्वयः। नियतमानसः योगी सदा एवं आत्मानं युज्यन् मत्संस्थां निर्वाणपरमां शान्तिम् अधिगच्छति। अन्ते सारांशश्च। इत्थम् इन्द्रियविषयेषु अप्रविशन् स्वमनः विनियन्त्र्य सदा आत्मनि एव युज्यन् योगी माम् एव स्थितमानं मोक्षपरं शान्तिं प्राप्नोति इति श्लोकस्य आशयः। धन्यवादः।